श्रीगुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ एकपञ्चाशत्तमं दशकम् अघासुरवधवर्णनम्। कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिः प्रगेतराम् समावृतो बहुतरवत्समण्डलैः सते मनैर्निरगमधीशजे मनैः विनिर्यतस्तव चरणाम्बुजद्वयात् उदञ्चितं त्रिभुवनपावनं रजः मघशयः पुलकधरैः कलेभरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयत्वैरलशाद्वले तले पशून् विभो भवति समं कुमारकैः अघासुरो न्यरुणदघाय वर्तनीं भयानकः सपदि शयानकाकृतिः महाचलप्रतिमतनूर्गुहानिभिः प्रसारितं प्रतिथमुखस्य कानने मुखोदरौ विकरणकौतुकाद्गताः कुमारकाः किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नगोदरम् क्व तत्तनौ पशुपकुले सवात्सके विदन्निदं त्वमपि विशेषितः प्रभो सुहृज्जनं विशरणमाशु रक्षितुम् गलेदरे विपुलितवर्ष्मणा त्वया महोरगे लुठति निरुद्धमारुते द्रुतं भवान् विदलितकण्ठमण्डलः विमोचयन् पशून् विनिर्ययौ क्षणं दिवि त्वदुपगमार्थमास्थितं महासुरप्रभव महो महत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थले नृतुरथो जगुःसुराः सविस्मयैः कमलभवादिभिर्सुरैः अनुद्धृतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषे स्वकैर्भवानतनुत भोजनोत्सवम् विषाणिकामपि मुरलीति नितम्बके निवेशयन् कबलधरः कराम्बुजे प्रहासयन् कलवचनैः कुमारकान् बुभूजितत्रिदशगणैर्मुदानुतः सुखाशनद्विह तव गोपमण्डले मखाशनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिदशवरैर्जगत्पते मरुत्पुरी निलय गदात् प्रपाहि मां नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।